वन्दिभिरते गुरीराः जलपूर्वण्डक्षमन्तः प्रजानां वन्दे मनः शिवसङ्कल्पमस्तु जत्प्रज्ञानमुदचेतो ज्योतिरन्तरव्रतं प्रयासु तस्मान्न कृते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यपरिग्रहीतमृतेन सर्वं येन विनस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् देशः सामजरूपि यस्मिन् निष्ठितार्धनामादिवाराः यस्मिन् सिद्धको सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुभारति यस्मादिव जन्मन्त्यन्ते पैकेट दे दो ना राधे जी खोल जगदिष्टं जगदिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरि ओम सहस्रशीर्षकापुरुषः सहस्रशः सहस्रपाद सर्वभूमिनो सर्वतस्त्वान्यतिशब्दशामूलं गुरुभक्तेवेदं सर्वं यद्भूतं यत्कर्माव्यम् उतावृतर्वशेषाणोदरन्नेनादिरोऽधि एतावानस्य महिमातो ध्यायाश्रभूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्याव्रतन्ति त्रिपादोदयकुरुणः पादोऽस्येहा भवत्पुनः ततो विवन्यकामशासनानशने तपति ततो गिराणजायतप्रिराजो अधिपूर्वः स जातो प्रत्यर्च्य पश्चाद्भूरिमतो पुरः तस्माद्गरात् सर्वभूतः सम्प्रतं प्रपराज्यम् पशूंस्तांश्चकरेवायव्यानारण्याग्राम्याश्च तस्माद्गरात् सर्वभूतप्रेतः सामानि जनीरे गन्धामूषि जनीरे तस्माद्यस्तस्मादजायत तस्मादस्मादजायन्त जेगेजो भयादतः गावो हजनीरे तस्मात् भजाभयः भी और इसमें भी ले लो मुखं दिव्यासीतिं बाहुकिमूलुपादापूज्येते ब्राह्मणोऽस्य मुखमासीदाहुराजन्यः वेदः गुरुदस्य वैश्यः वद्याकुशूद्रो अजायत चन्द्रमामनसोदाक्षोः सूर्यो अजायत शोकाद्वारिष्टप्राणस्तमुखादनिरजायत नाभ्याभासीदन्तर्क्षगुंशीषोऽन्यौ